अथ 30ोऽध्यायः। विदुर उवाच ये त्वया भीता ब्रह्मन् सुतः प्राचीनबर्हिषः ते रुद्रगीतेन हरिं सिद्धिमापुः प्रतोष्यकाम्। किं बार्हस्पत्येह परत्रवाथ कैवल्यनाथ प्रियपार्श्ववर्तिनः आसाद्य देवं गिरिशं यदृच्छया प्रापुः परं नूनमथ प्रचेतसः। मैत्रेय उवाच प्रचेतसोऽन्तरुदधौ पितुरादेशकारिणः जपयज्ञेन तपसा पुरञ्जनमतोषयन् दशवर्षसहस्रान्ते पुरुषस्तु सनातनः तेषामाविर्भूत्कृच्छ्रं शान्तेन शमयन् रुचा सुपर्णस्कन्धमारूढो मेरुशृङ्गमिवाम्बुदः पीतवासा मणिग्रीवः कुर्वन् वितिमिरादिशः काशिष्णुना कनकवर्णविभूषणेन भ्राजत्कपोलवदनो विलसत्किरीटः अष्टायुधैरनुचरैर्मुनिभिः सुरेन्द्रैरासेवितो गरुडकिन्नरगीतकीर्तिः पीनायताष्टभुजमण्डलमध्यलक्ष्म्या स्पर्धच्छ्रिया परिवृतो वनमालयाद्यः बर्हिष्मतः पुरुष आह सुतान् प्रपन्नान् पर्जन्यनादरुतया सघृणावलोकः। श्रीभगवानुवाच वरं वृणीध्वं भद्रं वो यूयं मे नृपनन्दनाः सौहार्देना पृथक् धर्मास्तुष्टोऽहं सहृदेन वः यो नु स्मरति सन्ध्यायां युष्माननुदिनं नरः तस्य भ्रातृष्वात्मसाम्यं तथा भूतेषु सहृदं ये तु मां रुद्रगीतेन सायं प्रातः समाहिताः स्तुवन्त्यहं कामवरान् दास्ये प्रज्ञां च शोभनां यद्यूयं पितुरादेशमग्रहीष्टमुदान्विताः अथोव उशती कीर्तिर्लोकाननुभविष्यति भविता विश्रुतः पुत्रो नवमो ब्रह्मणो गुणैः य एतामात्मवीर्येण त्रिलोकीं पूरयिष्यति कण्डोः प्रम्लोचया लब्धा कन्या कमललोचना तां चापविद्धां जगृहुर्भूरुहा नृपनन्दनाः क्षुत्क्षामाया मुखे राजा सोमः पीयूषवर्षिणीं देशिनीं रोदमानाया निदधे सदयान्वितः प्रजाविसर्ग आदिष्टः पित्रा मामनुवर्तत तत्र कन्यां वरारोहां तामुद्वहतमाचिरम् अपृथक् धर्मशीलानां सर्वेषां वह सुमध्यमा अपृथक् धर्मशीलेयं भूयात् पत्न्यर्पिताशया दिव्यवर्षसहस्राणां सहस्रमहतौजसः भौमान् भोक्ष्यथ भोगान् वै दिव्यांश्चानुग्रहान् मम अथ मय्यनपायिन्या भक्त्या पक्वगुणाशयाः उपयास्यथ मद्धाम निर्विद्य निरयादतः गृहेष्वाविशतां चापि पुंसां कुशलकर्मणां मद्वार्ता यातयामानां न बन्धाय गृहामताः न व्यवधृदये यज्ञो ब्रह्मैतद्ब्रह्मवादिभिः न मुह्यन्ति न शोचन्ति न हृष्यन्ति यतो गताः। मैत्रेय उवाच एवं ब्रुवाणं पुरुषार्थभाजनं जनार्दनं प्राञ्जलयः प्रचेतसः तद्दर्शनध्वस्ततमोरजो मला गिरा गृणन् गद्गदया सुहृत्तमम् प्रचेतस ऊचुः नमो नमः क्लेशविनाशनाय निरूपितोदारगुणाह्वयाय मनोवचो वेगपुरोजवाय सर्वाक्षमार्गैरगताध्वने नमः शुद्धाय शान्ताय नमः स्वनिष्ठया मनस्य पार्थं विलसद्वयाय नमो जगत्स्थानलयोदयेषु गृहीतमाया गुणविग्रहाय नमो विशुद्धसत्त्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्वतां नमः कमलनाभाय नमः कमलमालिने नमः कमलपादाय नमस्ते कमलेक्षण नमः कमलकिञ्जल्कपिशङ्गामलवाससे सर्वभूतनिवासाय नमो युङ्क्ष्महि साक्षिणे रूपं भगवता त्वेतदशेषक्लेशसंक्षयम् आविष्कृतं नः क्लिष्टानां किमन्यदनुकम्पितम् एतावत्त्वं हि विभुभिर्भाव्यं दीनेषु वत्सलैः यदनुस्मर्यते काले स्वबुद्ध्या भद्ररन्धन येनोपशान्तिर्भूतानां क्षुल्लकानामपि हताम् अन्तर्हितोऽन्तर्हृदये कस्मान्नो वेदनाशिषः असावेव वरोऽस्माकमीप्सितो जगतः पते प्रसन्नो भगवान् येषामपवर्गगुरुर्गतिः वरं वृणीमहेथापि नाथ त्वत्परतः परात् न ह्यन्तस्त्वद्विभूतीनां सोऽनन्त इति गीयसे
पारिजातेञ्जसा लब्धे सारङ्गोऽन्यन्न सेवते त्वदङ्घ्रिमूलमासाद्य साक्षात् किं वृणीमहि यावत्ते मायया स्पृष्टा भ्रमाम इह कर्मभिः तावद्भवत्प्रसङ्गानां सङ्गः स्यान्नो भवे भवे तुलयामलवेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः यत्रेड्यन्ते कथामृष्टास्तृष्णायाः प्रशमो यतः निर्वैरं यत्र भूतेषु नोद्वेगो यत्र कश्चन यत्र नारायणः साक्षात् भगवान्यासिनां गतिः संस्तूयते सत्कथासु मुक्तसङ्गैः पुनः पुनः तेषां विचरतां पद्भ्यां तीर्थानां पावनेच्छया भीतस्य किं न रोचेत तावकानां समागमः वयं तु साक्षात् भगवन् भवस्य प्रियस्य सख्यो क्षणसङ्गमेन सुदुश्चिकित्स्यस्य भवस्य मृत्योर्भिषक्तमं त्वाद्य गतिं गताः स्म यन्न स्वधीतं गुरवः प्रसादिता विप्राश्च वृद्धाश्च सदानुवृत्त्या आर्यानताः सुहृदो भ्रातरश्च सर्वाणि भूतान्यनसूययैव यन्नः सुतप्तं तप एतदीश निरन्धसां कालमदभ्रमप्सु सर्वं तदेतत्पुरुषस्य भूम्नो वृणीमहे ते परितोषणाय मनुस्वयंभूर्भगवान् भवश्च येन्ये तपोज्ञानविशुद्धसत्त्वाः अदृष्टपारा अपि यन्महिम्नः स्तुवन्त्यथो त्वात्मसमं गृणीमः नमः समाय शुद्धाय पुरुषाय पराय च वासुदेवाय सत्त्वाय तुभ्यं भगवते नमः मैत्रेय उवाच इति प्रचेतोभिरभिष्टुतो हरिः प्रीतस्तथेत्याह शरण्यवत्सलः अनिच्छतां यानमतृप्तचक्षुषां ययौ स्वधामानपवर्गवीर्यः अथ निर्याय सलिलात् प्रचेतस उदन्वतः वीक्ष्याकुप्यन्द्रुमैश्छन्नां गां रोद्धुमिवोच्छ्रितैः ततोऽग्निमारुतौ राजन्नमुञ्चन्मुखतो रुषा महिं निर्वीरुधं कर्तुं संवर्तक इवात्यये भस्मसात् क्रियमाणास्तान् द्रुमान् वीक्ष्य पितामहः आगतः शमयामास पुत्रान् बर्हिष्मतो नयैः तत्रावशिष्टा ये वृक्षा भीता दुहितरं तदा उज्जहरुस्ते प्रचेतोभ्य उपदिष्टाः स्वयंभुवा ते च ब्रह्मण आदेशान् मारिषामुपयेमिरे यस्यां महदवग्नानादजन्यजनयो निजः चाक्षुषे त्वन्तरे प्राप्ते प्राक्सर्गे कालविद्रुते यः ससर्ज प्रजा इष्टाः सदक्षो दैवचोदितः यो जायमानः सर्वेषां तेजस्तेजस्विनां रुचा स्वयोपादत्तदाक्ष्याच्च कर्मणां दक्षमब्रुवन् तं प्रजासर्गरक्षायामनादिरभिषिच्य च युयोजयुजन्यांश्च स वै सर्वप्रजापतीन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 30ोऽध्यायः।